वस्त्रयुग्मं गृहाण त्वं सूक्ष्मसूत्रविनिर्मितम्। सूक्ष्मकार्पासतन्तुभिः सुवर्णेन विराजितम्। श्री स्वामिनारायण परमात्मने नमः। वस्त्रयुग्मं समर्पयामि। यज्ञोपवीतम् शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। नवभिस्तन्तुभिर्युक्तं त्रिगुणं देवतामयम्। उपवीतं मया दत्तं गृहाण परमेश्वर। श्री स्वामिनारायण परमात्मने नमः। यज्ञोपवीतं समर्पयामि। मिश्रं लेपनं स्वीकुरु प्रभु। श्री अक्षरपुरुषोत्तमाय भक्तमण्डलसहिताय चन्दनं समर्पयामि। श्रीवासुदेव विमलामृतधामवासं नारायणं नरकतारणनामधेयम्। श्यामं सितं द्विभुजनरकतारणनामधेयम्। श्यामं सितं द्विभुजमेव चतुर्भुजं च त्वां भक्तिधर्मतनयं शरणं प्रपद्ये। शिक्षार्थमत्र निजभक्तिमतां नराणाम् एकान्तधर्ममखिलं परिशीलयन्तम्। अष्टाङ्गयोगकलनाश बाह्यान्तरिन्द्रियगणश्वसनादिदैव वृत्त्युद्भवस्थितिलयानपि जायमानान् स्थित्वा ततः स्वमहसा पृथगीक्षमाणम् त्वां भक्तिधर्मतनयं शरणं प्रपद्ये।